ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಬೇರೆ ಬೇರೆ ದೇವರ ಬಳಿ ಬೇರೆ ಬೇರೆ ಅಸ್ತ್ರಶಸ್ತ್ರಗಳಿವೆ. ಅದೇ ರೀತಿ ನಮ್ಮ ತಂದೆಯಾದ ಹನುಮಂತ ದೇವರ ಬಳಿ ಲಾಂಗೂಲಿ ಅಸ್ತ್ರವಿದೆ. ಲಾಂಗೂಲಿ ಅಸ್ತ್ರ ಅಂದರೆ ಏನು ಅಂತ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಇವತ್ತು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಹನುಮಾನ್ ಲಾಂಗೂಲಾಸ್ತ್ರ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಹನುಮಂತ ದೇವರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಪ್ರತಿ ಶನಿವಾರ ಕೇಳಿದ್ರೆ ಶಾರೀರಿಕ ಹಾಗೂ ಮಾನಸಿಕ ಬಲ ಹೆಚ್ಚಾಗುತ್ತದೆ, ಅಂಗಾಂಗಗಳಿಗೆ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ, ನಿಮ್ಮಲ್ಲಿರುವ ಎಷ್ಟೋ ತೊಂದರೆಗಳು ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ, ಸೀತಾಮಾತೆಯ ಆಶೀರ್ವಾದ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ನಿಮ್ಮ ಮೇಲೆ ಮಾಟಮಂತ್ರ ಪ್ರಯೋಗವಾಗಿದ್ದರೆ ಅದು ಪರಿಹಾರವಾಗುತ್ತದೆ ಮತ್ತು ಅನಾವಶ್ಯಕವಾಗಿ ನಿಮಗೆ ತೊಂದರೆ ಕೊಡುವ ಶತ್ರುಗಳ ನಾಶವಾಗುತ್ತದೆ. ಈಗ ಲಾಂಗೂಲಿ ಅಸ್ತ್ರ ಅಂದರೆ ಏನು ಅಂತ ತಿಳ್ಕೊಳ್ವ. ಲಾಂಗೂಲಿ ಅಂದರೆ ಹನುಮಂತ ದೇವರ ಬಾಲ ಅಂತ ಅರ್ಥ. ಹನುಮಂತ ದೇವರ ಬಾಲ ಅಸ್ತ್ರಕ್ಕಿಂತ ಕಡಿಮೆ ಏನೂ ಅಲ್ಲ ಮತ್ತು ಅವರ ಬಾಲ ಸಾಕ್ಷಾತ್ ಪಾರ್ವತಿ ತಾಯಿಯ ರೂಪ. ಹನುಮಂತ ದೇವರು ತಮ್ಮ ಬಾಲದಿಂದಲೇ ಸ್ವರ್ಣನಗರಿಯಾದ ಲಂಕೆಯನ್ನು ಸುಟ್ಟು ಹಾಕಿದ್ರು. ಹಾಗಾಗಿ ಹನುಮಂತ ದೇವರ ಬಾಲವನ್ನು ಲಾಂಗೂಲಿ ಅಸ್ತ್ರ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಗೆ ಅತಿ ಪ್ರಿಯವಾದ ಪಕ್ಷಿ ಯಾವುದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಸಿ ಗೂಬೆ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಲಾಂಗೂಲಿ ಅಸ್ತ್ರದಲ್ಲಿ ಏನನ್ನು ಕಟ್ಟಿರುತ್ತಾರೆ? ಎ ಗಂಧ, ಬಿ ಅರಶಿನ, ಸಿ ಘಂಟೆ, ಡಿ ಗಡಿಯಾರ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಹನುಮಾನ್ ಲಾಂಗೂಲಾಸ್ತ್ರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಲಾಂಗೂಲಾಸ್ತ್ರಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. ಹನುಮನ್ನಂಜನಿ ಸೂನೋ ಮಹಾಬಲ ಪರಾಕ್ರಮ ಲೋಲಲಾಂಗೂಲಿ ಪಾತೇನ ಮಮಾರಾತಿ ನಿಪಾತಯ ಸೀತಾಶೀರ್ವಾದ ಸಂಪನ್ನ ಸಮಸ್ತಾವಯವಾಕ್ಷತ. हनुमन्नञ्जनीसूनो महाबलपराक्रमा। लोललाङ्गूलिपातेन ममारातीर्निपातय। सीताशीर्वादसम्पन्न समस्तावयवाक्षता। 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 हनुमन्नञ्जनीसूनो महाबलपराक्रमा। लोललाङ्गूलिपातेन ममारातीन्निपातय। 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 सीताशीर्वादसम्पन्न समस्तावयवाक्षता। हनुमन्नञ्जनीसूनो महाबलपराक्रमा लोललाङ्गूलिपातेन ममारातीर्निपातय। सीताशीर्वादसम्पन्न समस्तावयवाक्षता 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 हनुमन्नञ्जनीसूनो महाबलपराक्रमा लोललाङ्गूलिपातेन ममारातीर्निपातय। सीताशीर्वादसम्पन्न समस्तावयवाक्षता। हनुमन्नञ्जनीसूनो महाबलपराक्रमा। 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 लोललाङ्गूलिपातेन ममारातीर्निपातय। सीताशीर्वादसम्पन्न समस्तावयवाक्षता।